अस्त्राय पट ॐ ऐं ह्रीं ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिज्जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं दग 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 अस्त्राय पट ॐ ऐं ह्रीं ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिज्जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं दग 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 अस्त्राय पट ॐ ऐं ह्रीं ॐ ऐं ह्रीं श्रीं మీకు ఒకటి ऐं नमो भगवते वातालि वातालि वाराहि కాంతి ఇలా కదులుతూ చూడండి. కాంతి वराहमुखि ఈ కాంతి అమ్మవారికి ఇలా కదులుతూ చూడండి ఒకసారి. अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः మాటకు చూడండి. मोघे मोघिनि नमः स्तम्भे स्तम्भिनि చూడండి नमः ప్రసాదానికి सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिज्जिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ग्लौं ఆడపడిసరి షూటింగ్ अस्त्राय